कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमानिकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। माता समस्तजगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रितजनप्रियदानशीले श्रीवेङ्कटेशदयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाददयिते दयानिधे। अत्र्यादिसप्तऋषयस्य मुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्ना शेषाद्रिशेखरविभो तव सुप्रभातम्। अत्र्यादिसप्तऋषयस्य मुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्ना शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति पाशाः पटिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहर बालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहर बालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केलिसुखः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्दचरितं तव नारदोऽपि भाषा समक्रमसकृत्करचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्दचरितं तव नारदोऽपि भाषा समक्रमसकृत्करचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाया निर्यत्युपान्तसरसी कमलादरोभ्या शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाया निर्यत्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम्। योषागणेन वरदानि विमत्यमानि घोषालयेषु दधिमन्तनतीव्रघोषाः रोषात् कलीं विदते ककुपश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम्। पद्मेशमित्रसतपत्रकताळिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्। चलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणिकप्लवनिर्मलाङ्गाः श्रेयोर्तिनोहर विरिञ्चि सनन्दनन्द्याः द्वारे वसन्ति वरवेत्र हठोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिविषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिसंवदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिविषाद्रिमुख्याम् आख्यां त्वदीयवसतेरनिसंवदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवा परा शिवसुरेश कृतानुधर्म रक्षोऽम्बुनाद पवमानधनादिनादाः भक्ताञ्जलि प्रवलिसन्निज शीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। दाटीषु ते विहकराज मृगादिराज नागादिराज गजराज हयादिराजाः सस्वाधिकारमहिमाधिकमर्तयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरी स्वर्भानुकेति दिविशत्प्रतिशत्प्रदानाः वन्दा सदा सचरमा विददा सदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकरणयः कुलतं लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराङ्गशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमां शयन्ताः मर्त्या मनुष्यभुवने मतिमर्शयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायकदयादिगुणामृताब्धे देवादिदेव जगदेकशरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्ग्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभपुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमटकोल नृसिंहवर्णिन् स्वामिन् परश्वत तपोधन रामचन्द्र सेष्मां च राम यदुनन्दन कल्किरूपा श्रीवेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गगणसारसुगन्धितीर्थं दिव्यं वियत्सरिः हेमघटेषु पूर्णं धृत्वाद्य वैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकसानि सरोरुहाणि सम्पूजयन्ति निनदैककुबो विहङ्गाः श्रीवैष्णवा सततमर्दितमङ्गलास्ते धर्माश्रयन्ति तव वेङ्कटसुप्रभातम्। भास्वानुदेति विकसानि सरोरुहाणि सम्पूरयन्ति निनदैककुबो विहङ्गाः श्रीवैष्णवास्ततमर्दितमङ्गलास्ते धर्माश्रयन्ति तव। वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवरः समहर्षयस्ते सन्तः सनन्दनमुखस्त्वतयोगिवर्या। दामोन्तिके तव हि मङ्गलवस्तुहस्ता श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्य गुणैकसिन्धो संसारसागरसमुद्धरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्य गुणैकसिन्धो संसारसागरसमुद्धरणैकसेतो वेदान्तवेद्य निजवैभव भक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपटे ह्यः सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृताङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं वृषाचलपटे ह्यः सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृताङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीरतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागतवत्सल सारनिधे परिपालय मां वृषशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागतवत्सल सारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसतै परितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसतै परितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरि। अधिवेङ्कटशैलमुदारमतेर्जनताभिमिताधिकदानरतात् परदेवतया गतितन्निगमै कमलादयितान्न परं कलये। अधिवेङ्कटशैलमुदारमतेर्जनताभिमिताधिकदानरतात् परदेवतया गतितन्निगमै कमलादयितान्न परं कलय। अभिरामगुणाकरदासरते जगदेकधनुर्धनधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे। अभिरामगुणाकरदासरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे। अवनीतनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। अवनीतनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोगसरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोगसरम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरदस्ते पदाम्बोजयुग्म प्रणामे च यागत्य सेवां करोमि। सकृत्सेवया नित्यसेवा फलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिना मया दोषान् अशेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। अज्ञानिना मया दोषान् अशेषान् विहितान् हरे क्षमस्व त्वं शेषशैलशिखामणे। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमानिकम्। कौसल्या सुप्रजा रामपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ नरशार्दूला कर्तव्यं दैवमानिकम्। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु। माता समस्त जगतां मधुकैटभारे वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनिश्रित जनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम्। तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे। अत्रादिसप्तऋषयस्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्ना शेषाद्रिशेखरविभो तव सुप्रभातम्। अत्रादिसप्तऋषयस्यमुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्ना शेषाद्रिशेखरविभो तव सुप्रभातम्। पञ्चाननाब्जभव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधास्तुवन्ति। पाशाः पटिः पठति वासरशुद्धिमारात् शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहर बालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। ईषत्प्रफुल्लसरसीरुहनारिकेलपूगद्रुमादिसुमनोहर बालिकानाम् आवादिमन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखरविभो तव सुप्रभातम्। उन्मील्य नेत्रयुगमुत्तमपञ्जरस्ताः पात्रावशिष्टकदलीफलपायसानि भुक्त्वा सलीलमथ केलिसुखः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्दचरितं तव नारदोऽपि भाषा समग्रमसकृत्करचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम्। तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्दचरितं तव नारदोऽपि भाषा समग्रमसकृत्करचारुरम्यं शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाया निर्यत्युपान्तसरसी कमलाधरोभ्या शेषाद्रिशेखरविभो तव सुप्रभातम्। भृङ्गावली च मकरन्दरसानुविद्धझङ्कारगीतनिनदैः सह सेवनाया निर्यत्युपान्तसरसी। शिरसि कमलोदरेभ्यः शेषाद्रिशेखर विभो तव सुप्रभातम्। योषागणेन वरदानि विमत्यमानि घोषालयेषु दधिमन्तन तीव्रघोषा रोषात् कलीं विदते ककुपश्च कुम्भा शेषाद्रिशेखर विभो तव सुप्रभातम्। पद्मेश मित्रशतपत्रकताळिवर्गा हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरी निनादमिव बिभ्रति तीव्रनादम् शेषाद्रिशेखर विभो तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्तर दिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीस्वामि पुष्करिणि कप्लव निर्मलाङ्गा श्रेयोर्तिनोहर विरिञ्चि सनन्दनन्द्याः द्वारे वसन्ति वरवेत्र हठोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचल वेङ्कटाद्रि नारायणाद्रि वृषभाद्रि विषाद्रि मुख्याम् आख्यां त्वदीय वसतेरनिसंवदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीशेषशैलगरुडाचल वेङ्कटाद्रि नारायणाद्रि वृषभाद्रि विषाद्रि मुख्याम् आख्यां त्वदीय वसतेरनिसंवदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम्। सेवा परा शिव सुरेश कृतानुधर्म रक्षोऽम्बुनाद पवमानधनादिनादाः भक्ताञ्जलि प्रवलि सन्निज शीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। दाटीषु ते विहकराज मृगादिराज नागादिराज गजराज हयादिराजाः सस्वाधिकारमहिमाधिकमर्तयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। सूर्येन्दु भौम बुध वाक्पति काव्यसौरी स्वर्भानुकेति दिविशत्प्रतिशत्प्रदाना त्वद्दासदास चरमा विददासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वत्पादधूलिभरितस्फुटितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्ष निजान्तरङ्गाः कल्पागमाकरनयः कुलतं लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। त्वद्गोपुराङ्गशिखराणि निरीक्षमाणा स्वर्गापवर्गपदवीं परमां शयन्ताः मर्त्या मनुष्यभुवने मतिमर्शयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीभूमिनायक दयादिगुणामृताब्धे देवादिदेव जगदेक शरण्यमूर्ते श्रीमन्ननन्तगरुडादिभिरर्चिताङ्ग्रे श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्स चिह्न शरणागत पारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठ माधव जनार्दन चक्रपाणे श्रीवत्स चिह्न शरणागत पारिजाता श्रीवेङ्कटाचलपते तव सुप्रभातम्। कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुट्मललोलदृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम्। मीनाकृते कमटकोल नृसिंहवर्णिन् स्वामिन् परश्वत तपोधन रामचन्द्र शेष्मां च। वेङ्कटाचलपते तव सुप्रभातम्। एलालवङ्गगणसारसुगन्धितीर्थं दिव्यं वियत्सरिः हेमघटेषु पूर्णं धृत्वाद्य वैदिकशिखामणयः प्रहृष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम्। भास्वानुदेति विकसानि सरोरुहानि सम्पूजयन्ति निनदैककुबो विहङ्गाः श्रीवैष्णवा सततमर्दितमङ्गलास्ते धर्माश्रयन्ति तव वेङ्कटसुप्रभातम्। भास्वानुदेति विकसानि सरोरुहानि सम्पूरयन्ति निनदैककुबो विहङ्गाः श्रीवैष्णवा सततमर्दितमङ्गलास्ते धर्माश्रयन्ति तव वेङ्कटसुप्रभातम्। ब्रह्मादया सुरवरः समहर्षयस्ते सन्तः सनन्दनमुखस्त्वतयोगिवर्या दामोन्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुद्धरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। लक्ष्मीनिवासनिरवद्यगुणैकसिन्धो संसारसागरसमुद्धरणैकसेतो वेदान्तवेद्यनिजवैभवभक्तभोग्या श्रीवेङ्कटाचलपते तव सुप्रभातम्। इत्थं वृषाचलपटे ह्यः सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृताङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। इत्थं वृषाचलपटे ह्यः सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमये स्मृताङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीरतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। कमलाकुचचूचुककुङ्कुमतो नियतारुणितातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। स चतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमने शरणागतवत्सलसारनिधे परिपालय मां वृषशैलपते। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसतै परितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरे। अतिवेलतया तव दुर्विषहैरनुवेलकृतैरपराधसतै परितं त्वरितं वृषशैलपते परया कृपया परिपाहि हरि। अधिवेङ्कटशैलमुदारमतेर्जनताभिमिताधिकदानरतात् परदेवतया गतितन्निगमै कमलादयितान्न परं कलये। अधिवेङ्कटशैलमुदारमतेर्जनताभिमिताधिकदानरतात् परदेवतया गतितन्निगमै कमलादयितान्न परं कलय। अभिरामगुणाकरदासरते जगदेकधनुर्धनधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे। अभिरामगुणाकरदासरथे जगदेकधनुर्धरधीरमते रघुनायक राम रमेश विभो वरदो भवदेव दया जलदे। अवनी। तनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। अवनीतनया कमनीयकरं रजनीचरचारुमुखाम्बुरुहं रजनीचरराजतमोमिहिरं महनीयमहं रघुराममये। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोगसनम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। सुमुखं सुहृदं सुलभं सुखदं स्वनुजं च सुखाय ममोगसनम् अपहाय रघुद्वहमन्यमहं न कथञ्चन कञ्चन जातु भजे। विना वेङ्कटेशं ननादो ननादः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। अहं दूरदस्ते पदाम्बोजयुग्म प्रणामे च यागत्य सेवां करोमि। सकृत्सेवया नित्यसेवाफलं त्वं प्रयच्छ प्रयच्छ प्रभो वेङ्कटेश। अज्ञानिनां मया दोषान् अशेषान् विहितान् हरे क्षमस्वत्वं क्षमस्वत्वं शेषशैलशिखामणि। अज्ञानिनां मया दोषान् अशेषान् विहितान् हरे क्षमस्वत्वं क्षमस्वत्वं शेषशैलशिखामणि।